अथ चतुर्थः सर्गः। स निर्जित्य पुरीं श्रेष्ठां लङ्कां तां कामरूपिणीं विक्रमेण महातेजा हनुमान् कपिसत्तमः अद्वारेण च महाबाहुः प्राकारमभिपुप्लुवे प्रविश्य नगरीं लङ्कां कपिराजहितङ्करः चक्रे सपादं सव्यं च शत्रूणां च शतुमूर्धने। प्रविष्ट सत्त्वसम्पन्नो निशायां मारुतात्मजः स महापथमास्थाय मुक्ता पुष्पविराजितम् ततस्तु तां पुरीं लङ्कां राम्यामभिययौ कपिः हसितोत्कृष्टनिनदैस्तूर्यघोषपुरःसरैः वज्राङ्कुशनिकाशैश्च वज्रजालविभूषितैः गृहमेघैः पुरी रम्या बभासे द्रौर्यवाम्बुदैः। प्रज्ज्वाल ततो लङ्का रक्षो गणगृहैः शुभैः सिताभ्रसदुसश्चित्रैः पद्मस्वस्तिकसंस्थितैः वर्धमानगृहैश्चापि सर्वतस्तु विभूषिता तां चित्रमाल्याभरणां कपिराजहितङ्करः राघवार्थं चरन् श्रीमान् ददर्श च ननन्द च। भवनाद्भवनं गच्छन् ददर्श पवनात्मजः विविधाकृतिरूपाणि भवनानि ततस्ततः शुश्रावमधुरं गीतं त्रिस्थानस्वरभूषितं स्त्रीणां मदसमृद्धानां दिवि चाप्सरसामिव। शुश्रावकाञ्चीनिनदं नूपुराणां च निस्वनं सोपाननिनदांश्चैव भवनेषु महात्मनाम् अस्फोटितनिनादांश्च क्रीडितांश्च ततस्ततः शुश्रावजपतां तत्र मन्त्रान् रक्षो गृहे शिवये स्वाध्यायनिरतांश्चैव यातुधानान् ददस्ततः रावणस्तव संयुक्तान् गर्जसो राक्षसानपि राजमार्गं समावृत्य स्थितं रक्षो बलं महत् ददश्च मध्यमे गुल्मे रावणश्च चरान् बहून्। दीक्षितान् जटिलान् मुण्डान् गोजिनाम्बरवाससः दर्भमुष्टिप्रहरणान् अग्निकुण्डायुधास्तथा कूटमुद्गरपाणिश्च दण्डायुधधरानपि एकाक्षानेककर्णांश्च लम्बोदरपयोधरान् करालान् भुग्नवक्त्रांश्च विकटान् वामनास्तथा दन्विनखङ्गिनश्चैव शतघ्निमुसलायुधान् परिघोत्तमहस्तांश्च विचित्रकवचोज्ज्वलान् नातिस्थूलान् नातिकृशान् नातिगीर्घातिह्रस्वकान् नातिगौरान् नातिकृष्णान् नातिकुब्जान्न वामनान् विरूपान् बहुरूपांश्च सुरूपांश्च सुवर्चसः ध्वजीन् पताकिनश्चैव ददश्च विविधायुधान्। शक्यवृक्षायुधांश्चैव पट्टिशासनिधारिणः क्षेपणे पाशहस्तांश्च ददर्श स महाकपिः स्रग्वीणस्त्वनुलिप्तांश्च वराभरणभूषितान्
नानावेशसमायुक्तान् यथा स्वैरगतान् बहून् तीक्ष्णशूलधरांश्चैव वज्रिनश्च महाबलान् शतसाहस्रमव्यग्रमारक्षं मध्यमं कपिः रक्षोधिपतिनिर्दिष्टं ददर्शान्तःपुराग्रतः ततदा तद्गृहं दृष्ट्वा महाहाटकतोरणं राक्षसेन्द्रस्य विख्यातमद्रिमूर्ध्नि प्रतिष्ठितं पुण्डरीकावतंसाभिः परिकाभिरलङ्कृतं प्राकारारुतमत्यन्तं ददर्श स महाकपिः त्रिविष्टपनिभं दिव्यं दिव्यनाननिदादितं वाजिहेषितसङ्घुष्टं नादितं भूषणैस्तथा रसैर्यानैर्विमानश्च तथा हयजैः शुभैः वारणश्च चतुर्दन्तैः श्वेताभ्रणचयोपमैः भूषितं रुचिरद्वारं मत्तैश्च मृगपक्षिभिः रक्षितं सुमहावीर्यै यातुधानैर्सहस्रशः सहेमजाम्बूनदचक्रवालं महार्घमुक्तामणिभूषितान्तं परार्ध्यकालागुरुचन्दनाक्तं सरावणान्तःपुरमाविवेश इत्यार्षे श्रीमद् रामायणे वाल्मीकीय आदिकाव्ये सुन्दरकाण्डे चतुर्थः सर्गः।